ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च निर्गुणैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुद्यां तत्र वैदिकप्रक्रियां पठन्तः स्मः। वैदिकप्रकरणस्यास्य तत्र अष्टमस्य अध्यायस्य अस्माकं क्रमे द्वितीयः पाठः गतपाठः प्रवृत्तः। अत्र सर्वादौ अस्माभिः सूत्रं पठितं प्रणवष्टेः इति। तत्र यज्ञकर्मणि टेरोम् इत्यादेशः स्यात् इति अर्थः दृष्टः। अपान् रेतांसि जिन्वतों टेः किं हलन्ते अन्यस्य मा भूत् इति तत्र उदाहरणानि प्रत्युदाहरणानि च दृष्टानि। अग्रे सूत्रं पठितं याज्यान्तः। ये याज्यामन्त्रास्तेषामन्त्यस्य टेः प्लुतः यज्ञकर्मणि जिह्वामग्ने चकृषे हव्यवाहाम् अन्तः किं याज्ञानां ऋचां वाक्यसमुदायरूपाणां प्रतिवाक्यं टेः स्यात् तन्मा भूते तदर्थं तत्र अन्तग्रहणं कृतम् इत्युच्यते। ततः अतएव तत्र उक्तं सर्वान्तस्य च इष्यते इति। ततः सूत्रं पठितम् अस्माभिः ब्रूहि प्रेष्य षौषड्वौषडावहानामादेः इति। तस्य अर्थः दृष्टः। येषाम् आदेः प्लुतः यज्ञकर्मणि। ब्रूहि इत्यादयः ये वर्तन्ते शब्दाः प्रतिशब्दं यः आदिः वर्तते स्वरः तस्य प्लुतो भवति यज्ञकर्मार्थे गम्यमाने इत्युक्तम्। तत्र अग्नये अनुब्रूहि अग्नये गोमयानि प्रेष्य अस्तु षौषट् सोमस्याग्ने व्रीहि वौषट् अग्निमावह इमानि उदाहरणानि अत्र क्रमशः दृष्टानि। तदनन्तरं सूत्रं पठितम् अग्नीत् प्रेषणे परस्य च। अग्नीतः प्रेषणे आदेः प्लुतः तस्मात् परस्य च आश्रावय इति उदाहरणं दृष्टं। ततः विभाषा पृष्ठप्रतिवचने हे हे इति अग्रिमं सूत्रं पठितं। तत्र पृष्ठप्रतिवचने गम्यमाने तत्र वाक्ये प्रयुज्यते यः हि इति शब्दः तस्य प्लुतः भवति। अकार्षी हि कटम् इति पृच्छ्यते। अकार्षं हि अकार्षं हि विकल्पेन भवति इति कृत्वा पक्षे अकार्षं हि इति अपि भवति। ततः पृष्ठेति किं कटं करिष्यति हि हेः किं कटं करोति ननु इमानि प्रत्युदाहरणानि अपि दृष्टानि। ततः निगृह्यानुयोगे च इति अग्रिमं सूत्रं पठितं। तत्र उक्तम् अत्र यद्वाक्यं तस्य टेः प्लुतो भवति इति। अद्य अमावास्य इत्याथ अमावास्या इत्येवं वादिनं युक्त्या स्वमतात् प्रत्याव्य एवम् प्रयुज्यते। अद्य अमावास्येत्याथ एवं प्लुतविधानं तत्र द्रष्टव्यं। ततः सूत्रं पठितम् आम्रेडितं भर्त्सने। तत्र भर्त्सने गम्यमाने तत्र भर्त्सनप्रसङ्गे आम्रेडिसंज्ञकस्य प्लुतः भवति। दस्यो घातयिष्यामि त्वाम् अत्र भर्त्सनं वर्तते। तत्र उक्तम् आम्रेडितग्रहणं द्विरुक्तोपलक्षणं तेन चौरा इत्यपि तत्र प्लुतविधानं भवति कृतद्वित्वस्यापि शब्दस्य इति भावः। ततः तत्र अग्रे सूत्रं पठितम् अङ्गयुक्तं तिङाकाङ्क्षम् इति। तस्य अङ्ग इत्यनेन युक्तं तिङन्तं प्लवते इति
अर्थः अस्माभिः दृष्टः। अङ्ग कूजा इदानीं ज्ञास्यसि जाल्मा, अङ्गकूजा इदानीं ज्ञास्यसि जाल्मा, एवमत्र प्लुतविधानं भवति। अङ्गयुक्तत्वम् अत्र वर्तते। तिङन्तं कूज इति पदं तस्य प्लवः अर्थात् प्लुतविधानं भवति इति भावः। ततः तिङ् किम् अङ्गदेवदत्तमिथ्या वदसि। अत्र देवदत्त इत्यस्य तत्र तिङ् त्वन् नास्ति इति भावः। आकाङ्क्षं किम् अङ्गपच नैतदपरम् आकाङ्क्षति भर्त्सने इत्येव। अङ्ग अधीष्वभक्तं तव दास्यामि इति प्रत्युदाहरणानि चापि दृष्टानि। ततः सूत्रं पठितं विचार्यमाणानां वाक्यानां प्लुतः भवति इति सूत्रस्य अर्थः दृष्टः। होतव्यं दीक्षितस्य गुहा इ। अत्र गुहा इत्यत्र हकारोत्तरवर्तिनः आकारस्य प्लुतविधानं कृतं। न होतव्यमिति होतव्यं न होतव्यमिति विचार्यते। प्रमाणैर्वस्तुतत्वपरीक्षणं विचारो भवति इति विचारस्य विषये अपि उक्तवान् ग्रन्थकारः। ततः तत्र पूर्वन्तु भाषायाम् इति अग्रिमं सूत्रम् अस्माभिः पठितं। विचार्यमाणानां पूर्वमेव प्लवते इति। अहिर्नो रज्जुर्नो प्रयोगापेक्षं पूर्ववत्वं भाषाग्रहणात् पूर्वयोगश्छन्दसि इति ज्ञायते इति पठितं। तदनन्तरं प्रतिश्रवणे च इति सूत्रस्य अर्थविचारः अस्माभिः कृतः। उदाहरणानि तु द्रष्टव्यानि सन्ति। तत्र उक्तं वाक्यस्य टेः प्लुतः अभ्युपगमे प्रतिज्ञाने श्रवणाभिमुख्ये च वाक्यस्य टेः प्लुतः भवति इति भावः। गां मे देहि भोः इत्यादीनि उदाहरणानि तु चर्चनीयानि वर्तन्ते। परन्तु अग्रिमपाठस्य आरम्भात् पूर्वं तत्र अस्माभिः गतपाठस्य अन्ते काः व्याख्यापङ्क्तयः पठिताः इति एकवारं वयं पश्यामः। तत्र आम् पूर्वन्तु पूर्वेणैव सिद्धे नियमार्थमिदं तु शब्दस्त्वर्थतोऽवधारणार्थः यथैवं विज्ञायते पूर्वमेव प्लुत इति मैवं विज्ञायि पूर्वं भाषायामेवेति। उदाहरणे तु शब्दः वितर्के प्रतिश्रवणार्थमाह अभ्युपगमे इत्यादि अङ्गीकारे इत्यर्थः। प्रतिज्ञाने इति अत्रोभयत्रापि गतिसमासः अर्थद्वयेपि प्रतिपूर्वशृणोति प्रसिद्धः आभिमुख्ये चेति। अत्र लक्षणेनाभिप्रतीयाभिमुख्ये इत्यव्ययी भावः इति तत्र एतावत् पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। ततः इदानीम् उदाहरणानि पश्यामः। अयम् अस्माकं क्रमे गतपाठः द्वितीयः पाठः अष्टमस्य अस्य अध्यायस्य वैदिक्यां प्रक्रियायां प्रवृत्तः। अधुना तावत् वैदिक्यां प्रक्रियायाम् अष्टमस्य अध्यायस्य तृतीयः अग्रिमः पाठः अस्माकं क्रमे आरब्धः भवति। तत्र वाक्यस्य टेः प्लुतः अभ्युपगमे प्रतिज्ञाने श्रवणाभिमुख्ये च भवति इत्युक्तं खलु। प्रतिश्रवणस्य त्रयः अर्थः अभ्युपगमे प्रतिज्ञाने श्रवणाभिमुख्ये च। सम्यक् इत्यस्ति। तर्हि तत्र अभ्युपगमे उदाहरणं पश्यामः। गां मे देहि भोः
हन्त ते ददामि, हन्त ते ददामि इति प्लुतविधानं न वा? नाम तत्र प्रथमः यः अर्थः उक्तः खलु, अभ्युपगमः नाम स्वीकारः इति भावः, न वा? तर्हि गां मे देहि भोः हन्त ते ददामि इति। प्रकृते ददामि इत्यत्र यः इकारः वर्तते, अस्य इकारस्य प्लुतविधानम् अत्र भवति, प्लुतविधानमत्र विधीयते। ततः नित्यः शब्दो भवितुमर्हति इत्यपि अस्ति। प्रकृते अयं प्रसङ्गः वर्तते प्रतिज्ञानस्य। नित्यशब्दः भवितुमर्हति इति प्रकृते शब्दस्य नित्यत्वस्य प्रतिज्ञा प्रसङ्गः वर्तते। अतः प्रकृते ति इति यः वर्तते, तत्र यः इकारः वर्तते, तस्य प्लुतविधानं प्रकृतसूत्रेण अवगन्तव्यम् इति भावः। सम्यक्। ततः अग्रे उदाहरणं नाम अग्रिमः अर्थः भवति श्रवणाभिमुख्यं। ततः दत्त किमात्थ इति। दत्त किमात्थ इति, दत्त इति तत्र सम्बोधने अस्ति, किमात्थ इति मध्यमपुरुषस्य एकवचने। किं ब्रूषे इत्येवं पृच्छ्यते। अत्र श्रवणाभिमुख्यं गम्यते, श्रवणस्य आभिमुख्यं प्रकृते वर्तते इति कृत्वा आत्थ इत्यत्र तत्र विद्यमानस्य थकारोत्तरवर्तिनः परस्य अकारस्य प्लुतविधानं भवति खलु। आत्थ इत्यस्य च रूपसिद्धिः अस्माभिः पूर्वं सुष्ठु साधितैव। ततः व्याख्याता कथयति किमात्थिति किं ब्रूषे इत्येव पृच्छ्यते। अत्र श्रवणाभिमुख्यं गम्यते एवम्। एतावान् विशेषः अस्मिन् सूत्रे, अस्य सूत्रस्य उदाहरणेषु अस्माभिः दृष्टः। अधुना अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति अनुदात्तं प्रश्नान्ताभिपूजितयोः इति। तत्र अनुदात्तम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। प्रश्नान्ताभिपूजितयोः इति सप्तमी विभक्तेः द्विवचनान्तं पदं भवति। तत्र प्रश्नस्य अन्तः प्रश्नान्तः, प्रश्नान्तश्च अभिपूजितञ्च प्रश्नान्ताभिपूजिते तयोः प्रश्नान्ताभिपूजितयोः एवं विग्रहः ज्ञेयः। वाक्यस्य टेः प्लुतः इति सूत्रम् अनुवर्तते, पदस्य इति च अधिकारः वर्तते। तत्र मूले कथयति अनुदात्तः प्लुतः स्यात् किल। अनुदात्तविधानं यस्य स्वरस्य कृतं वर्तते तस्य प्लुतत्वं भवति। प्रश्नान्ताभिपूजितयोः अर्थयोः गम्यमाने। प्रकृते प्रश्नार्थे वाक्ये प्रश्नशब्दः प्रयुज्यते। व्याख्याता कथयति अनुदात्तं प्रश्नवाक्ये यच्चरमं प्रयुज्यते सः प्रश्नान्तः। नानेन प्लुतः विधीयते, किन्तु दूराद्धूतादिषु विहितस्य प्लुतस्य उदात्तत्वे प्राप्ते प्रश्नान्ताभिपूजितयोः अनुदात्तगुणधर्मं विधीयते तावदेव। तदाह दूराद्धूतादिष्विति एवं खलु।
मूले द्रष्टव्यं दूराद्धूतादिषु सिद्धस्य प्लुतस्य अनुदात्तत्वमात्रमनेन विधीयते इति व्याख्याता कथयति तत्रैषा वचनव्यक्तिः प्रश्नान्ते अभिपूजिते च यः प्लुतः सः अनुदात्तः भवति इति सूत्रार्थः ज्ञेयः तत्र अभिपूजिते दूराद्धूते इति प्लुतः इति इतरत्र तु अनन्त्यस्यापि प्रश्नाख्यानयोः इति अस्तु पश्यामः तत्र उदाह्रियते अग्निभूता इ पटा उ अग्निभूते पटो एतयोः प्रश्नान्ते टेरनुदात्तः प्लुतः अत्र अग्निभूते पटो इति भवति वस्तुतः सम्बोधनान्तत्वेन इदं वर्तते प्रकृते दूराद्धूते च तत्र प्लुतविधानं क्रियते ततः प्रकृते अग्रे सूत्रं पठिष्यते एचो प्रगृह्य स्यादूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येतुतौ इति नाम ए इत्यत्र विद्यमानः यः अकारः तस्य एव प्लुतविधानं भवति ततः पश्चात् इकारस्य पृथक् उच्चारणं भवति एवं पटो इत्यत्र विद्यमानः यः ओकारः तत्र विद्यमानः यः अकारः तस्य एव प्लुतविधानं भवति उकारस्य पृथक्तया उच्चारणं भवति प्रकृते तु प्रकृतसूत्रेण तु यः प्लुतः विहितः वर्तते तस्य अनुदात्तत्वं विधीयते तावदेव अस्ति रोल् तावदेव अस्य सूत्रस्य अत्र कार्यं वर्तते सम्यक् तर्हि तदेव तत्र मूले स्पष्टम् उक्तवान् खलु अग्निभूते पटो एतयोः प्रश्नान्ते टेरनुदात्तः प्लुतः व्याख्याता अत्र किं कथयति अगमः पूर्वान् ग्रामान् इत्येतद्वाक्यम् अग्निभूते पटो इत्यनन्तरेण समाप्तं तत्र अगमः इत्येवम् आदीनाम् अनन्त्यस्यापि प्रश्नाख्यानयोः इति स्वरितः प्लुतः एवं खलु अग्निभूते पटो अनयोः अनुदात्तः सम्यक् अभिपूजिते उदाहरणं तर्हि अनयोः अनुदात्तविधानम् एतेन भवति अन्यस्य तु प्रश्नाख्यानयोः इत्यनेन प्लुतः स्वरितः सः स्वरितसंज्ञकः भवति इति भावः परन्तु प्रकृते तु अग्निभूते पटो अनयोः अनुदात्तविधानम् अनुदात्तस्वरविधानं क्रियते इति तर्हि एतद् तत्र प्रश्नान्ते अर्थे गम्यमाने अस्माभिः प्लुतस्य उदात्तत्वस्य उदाहरणं दृष्टम् अभिपूजिते उदाहरणमाह व्याख्यातः नाम अभिपूजितार्थे इदानीम् उदाहरणमग्रे उच्यते शोभनः खल्वसि माणवक अत्र अभिपूजितत्वं वर्तते तर्हि प्रकृते माणवक इत्यत्र यः वर्तते ककारात् परतः अकारः तस्य यः तत्र यः प्लुतः वर्तते तस्य तद् दूराद्धूते च इति एतेन प्लुतविधानं ततः अनुदात्तं पदमेक नैव अनुदात्तं प्रश्नान्ताभिपूजितयोः इति यत् सूत्रमधुना पठितं तेन अनुदात्तस्वरविधानम् अस्य प्लुतस्य भवति इति भावः उदात्तः च नाम नीचैरनुदात्तः उदात्तः च नाम उच्चैरनुदात्तः इति भवति समाहारः च स्वरितः भवति इति पूर्वं पठितम् आम् तत्तच्छाखानुरोधेन एतेषाम् उदात्तानाम् अनुदात्तानां स्वरितानां च स्वराणाम् उच्चारणे भेदः भवितुम् अर्हति यतः उच्चारणं तु परम्परया एव
एतेषां स्वराणां क्रियते शाखा परम्परया अथवा वैदिकानां परम्परया इति भावः। इति अयमत्र विशेषो भवति। अग्रिमं सूत्रम् अधुना पठामः। तत्र व्याख्याता इङ्गितं करोति चिदिति चोप, साक्षात् अव्यवहितम् अग्रिमं सूत्रं वर्तते। समग्रं सूत्रं भवति चिदिति चोपमार्थे प्रयुज्यमाने इत्यस्ति। चित् इति अव्ययं भवति, इति इत्यपि अव्ययं भवति, च इति अपि अव्ययम् अस्ति, उपमार्थे इति सप्तम्यन्तं भवति, प्रयुज्यमाने इति सप्तमीविभक्तेः एकवचनान्तं भवति। उपमायाः अर्थः उपमार्थः तस्मिन् उपमार्थे अनुदात्तं प्रश्नान्ताभिपूजितयोः इत्यतः अनुदात्तम् इत्यनुवर्तते। वाक्यस्य टेः प्लुतुदात्तः इत्यतः वाक्यस्य टेः प्लुतः इत्यनुवर्तते। पदस्य इति च अधिकारः अत्र अस्ति। तत्र मूले कथयति वाक्यस्य टेः अनुदात्तः प्लुतः। व्याख्याता सरलीकृत्य सूत्रार्थं बोधयन्नस्ति। चित् इति एतन्निपाते उपमानार्थे प्रयुज्यमाने वाक्यस्य टेः अनुदात्तः प्लुतः भवति इत्यर्थः। नाम क्वचित् चित् इति प्रयुक्तं स्यात् वाक्ये, तत्र टेः अनुदात्तः प्लुतः भवति। नाम यः प्लुतः तत्र विहितः भवति सः अनुदात्तः भवति इति भावः। एवं किल, अनुदात्तप्लुतः सः भवति इति भावः। प्लुतोऽप्यत्राज् विधीयते न गुणमात्रम्। अस्तु, उदाहरणं पश्यामः। तत्र अग्निचिद्भायात्, अग्निचिद्भायात् प्रकृते अग्निरिव भायात् इति चोक्तं खलु। अग्नेः इव सः अपि प्रकाशमानः भवतु इति। प्रकृते चिद् इत्येतस्य शब्दस्य प्रयोगः कृतः एव वर्तते। अतः भायात् इत्यत्र अन्त्यः यः स्वरः वर्तते आ, तस्य प्लुतत्वं प्लुत अनुदात्तत्वविधानं क्रियते। सः अनुदात्तः प्लुतः च भवति इति भावः, अथवा सः अनुदात्तः प्लुतः भवति इति भावः। सम्यक्। अपि च अग्निरिव भायात् उपमां स्पष्टीकर्तुं तत्र एवं लिखन्नस्ति, अग्निरिव भायात् इति। ततः अग्निचिदिव भायात्, तत्र अग्निचिद् भायात् इति मूले अस्ति खलु। व्याख्याता किं कथयति, अग्निचिदिव भायात्। तत्र अर्थः यः उक्तः वर्तते तस्य विवेचनं कुर्वन् अस्ति। अस्तु, पश्यामः। व्याख्याता अग्रे किं कथयति इति पश्यामः। इति किं नाम चिदिति इति ग्रहणं कृतं खलु। अक्रियमाणे तस्मिन् उपमाने अर्थे कस्मिंश्चित् शब्दे प्रयुज्यमाने चिच्छब्दः प्लुतः इति विज्ञायेत। इति शब्दे तु सति प्रयुज्यमाने इत्येतत् चित् शब्दस्य विशेषणं प्लुतस्तु वाक्यस्य टेः इति अधिकारात् तस्यैव भवति इति मनसि विभाव्य उदाहरणमुखेनाह अग्निचिदिव भायादिति। अत्र न चिच्छब्दस्य प्लुतः किन्तु भायादित्यस्य एव। अक्रियमाणे तु इति शब्दे चिच्छब्दस्य एव प्लुतः स्यात्। अग्निचिद् भायादित्यत्र न स्यादिति भावः। अतः अग्निचिद् भायात् इत्यत्र वाक्यस्य अन्त्यः यः वर्तते तस्यैव प्लुतविधानं भवति। अन्यथा चित् इत्येतस्य एव इकारस्य प्लुतविधानं
भवति स्म तन्मा भूतेदर्थम् इति ग्रहणं कृतं वर्तते इति अत्र अस्माभिः अवगन्तव्यं भवति। समीचीनं। ततः आम्, उपमार्थे किम् इत्युक्तं खलु। मूले उपमार्थे किम् उपमार्थे इति दलनिवेशः सूत्रे कुतः कथञ्चिदिति मूले उक्तं खलु। कथञ्चिदाहुः अत्र कष्टे चिच्छब्दः न तु उपमार्थे चिच्छब्दः इति भावः। प्रयुज्यमाने किम् उपमार्थे प्रयुज्यमाने इति प्रयुक्तं खलु। प्रयुज्यमाने इत्येतस्य प्रयोजनं किम् अस्ति तत्र उक्तं मूले। अग्निर्माणवको भायात्। अग्निरिव माणवकः दीप्यते इत्यर्थः। अत्र उपमानार्थस्य गम्यमानत्वात् अस्ति चिच्छब्दस्य प्रतीतिः, प्रयोगस्तु नास्ति। यद्यन्येषां किं वदति, यद्यन्येषामपि उपमानार्थानाम् इवादीनाम् अस्ति प्रतीतिः, तथापि चिच्छब्दस्यापि तावद् अस्ति इति भावः। नाम सरलः विषयः अस्ति। पश्यन्तु, प्रकृते नाम उपमानार्थः विद्यमानः अस्ति, परन्तु चिच्छब्दस्य साक्षात् प्रकृतिप्रयोगः नास्ति इति भावः। चिद् इत्येतस्य प्रयोगः खलु वाक्यापेक्षितः। सः प्रयोगः अग्निर्वाणको भायात् इत्यत्र नास्ति। तत्स्पष्टतया व्याख्यात्रापि उक्तमेव इति अयम् अत्र विशेषः वर्तते। वस्तुतः स्वरप्रकरणं तु अग्रे आगमिष्यति, परन्तु स्वरविधानम् अत्रैव वयं पठन्तः स्मः। बहुविधं भवतु। अग्रे अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं करोति उपरि स्विदासीदिति। मूले पश्यामश्चेत् उपरि स्विदासीदिति च। उपरि इति अव्ययं वर्तते, स्विद् इत्यपि अव्ययं वर्तते, आसीत् इति तु क्रियापदं भवति। असधातोः तत्र लङि इदं क्रियापदं भवति। अनुदात्तं प्रश्नान्ताभिपूजितयोः इत्यतः अनुदात्तम् इत्यनुवर्तते। वाक्यस्य टेः प्लुत उदात्तः इत्यतः वाक्यस्य टेः प्लुतः इत्यनुवर्तते। पदस्य इति च अधिकारः प्रकृते वर्तते। सम्यक्। तत्र मूले कथयति, नाम सूत्रार्थः द्रष्टव्यः। आम्, टेः प्लुतः अनुदात्तः स्यात्, नाम उपरि स्वित् आसीत् इति वाक्यस्य टेः टिसंज्ञकस्य भागस्य अनुदात्तः प्लुतः भवति इति अर्थः। उपरि स्विदासीत् इति उदाहरणं भवति। सम्यक्। तत्र व्याख्याता कथयति अत्रापि विचार्यमाणानाम् इति विहितस्य प्लुतस्य गुणमात्रं विधीयते। नाम यः प्लुतः वर्तते तस्य अनुदात्तमात्रं विधीयते इति भावः। मूले किं कथयति, उपरि स्विदासीत् इति उक्तवान् खलु। अधः स्विदासीत् इत्यत्र तु विचार्यमाणानाम् इत्युदात्तः प्लुतः, परन्तु व्याख्याता तु भिन्नरीत्या कथयति खलु। अत्रापि विचार्यमाणानाम् इति विहितस्य प्लुतस्य गुणमात्रं विधीयते। वस्तुतः मूले तु तथा न। मूले तु किं कथयति, अधस्विदासीद् इत्यत्र तु विचार्यमाणानाम् इत्युदात्तः प्लुतः, तत्र उदात्तः प्लुतः भवति। प्रकृते तु अनुदात्तः प्लुतः विधीयते उपरि स्विदासीत् इत्यत्र। एवं खलु। अतः व्याख्यायां तत्र मूले च कश्चन भेदः मया लक्ष्यमाणः वर्तते। इतोपि विशेषेण अत्र चिन्तयितुं शक्यमपि। अस्तु। ततः अग्रिमं सूत्रम् इदानीं पश्यामः।
व्याख्याता इङ्गितं करोति स्वरितमाम्रेडिते मूलं पश्यामश्चेत् स्वरितमाम्रेडिते सूयासम्मतिकोपकुत्सनेषु इत्यस्ति। एतावता अनुदात्तः प्लुतः दृष्टः, इदानीं स्वरितः प्लुतः पठ्यते अनेन सूत्रेण। तत्र स्वरितम् इति प्रथमान्तं भवति, आम्रेडिते इति सप्तम्यन्तं भवति, असूयासम्मतिकोपकुत्सनेषु इति सप्तमी विभक्तेः बहुवचनान्तं भवति। सम्यक्। तत्र असूयासम्मतिकोपकुत्सनेषु इत्यत्र विग्रहः नाम तद् इतरेतरयोगद्वन्द्वः भवति। असूया च सम्मतिश्च कोपः च कुत्सनञ्च, असूयासम्मतिकोपकुत्सनानि तेषु असूयासम्मतिकोपकुत्सनेषु इत्येवं विग्रहः द्रष्टव्यः। ततः मूले उक्तं सूत्रार्थः स्वरितः प्लुतः स्यात् आम्रेडिते परे असूयादौ गम्यमाने। व्याख्याता किं कथयति? उदाहरणे सर्वत्र वाक्यादेरामन्त्रितस्य इति द्विर्वचनं, तेन सूत्रेण प्रकृते द्वित्वं विधीयते इति कथयति व्याख्याता। समग्रं सूत्रं कथं? वाक्यादेरामन्त्रितस्यासूयासम्मतिकोपकुत्सनभर्सनेषु इति सूत्रं पूर्वम् अस्माभिः पठितं वर्तते। सम्यक्। एतेन द्विर्वचनं भवति। तर्हि असूयायां तत्र अभिरूपक रिक्तन्ते आभिरूप्यम् एवं खलु। नाम भो सुन्दरा सुन्दर, तव सुन्दरता प्रयोजनरहिता। तर्हि अत्र अभिरूपक इत्यत्र तद् वाक्यादेरामन्त्रितस्य असूयासम्मतिकोपकुत्सनभर्सनेषु इत्यनेन सूत्रेण द्वित्वं भवति। आम्रेडिते परे नाम द्वितीयखण्डः अभिरूपक इति रूपेण यः श्रूयते तस्मिन् परतः प्राक्तनः अभिरूपक इति यः शब्दः वर्तते तस्य प्लुतविधानम् अत्र भवति। असूयार्थे इदं सम्मतौ अभिरूपक शोभनोऽसि अत्र सम्मतिः वर्तते, स्वीकार्यता, त्वं सुन्दरोऽसि इति भावः। द्वित्वं पूर्ववत् प्रकृतसूत्रेण स्वरितः प्लुतः, गत उदाहरणे अपि स्वरितः प्लुतः विधीयते। कोपमस्ति अग्रे, अविनीतक इदानीं ज्ञास्यसि जाल्मा नाम तिष्ठ अधुनैव ज्ञास्यसि परिणामम् इति। तर्हि अत्रापि वाक्यादेरामन्त्रितस्य इत्यादिना द्वित्वम् आम्रेडिते परतः पूर्वस्य अन्त्यस्य स्वरितः प्लुतः भवति इति भावः। ततः कुत्सने शाक्तिका रिक्ता ते शक्तिः एवं खलु। तव शक्तिः गता रिक्ता, अत्र कुत्सनार्थस्य इदमुदाहरणं भवति। वाक्यादेरामन्त्रितस्य इत्यादिना द्वित्वम् आम्रेडितं लभ्यते चेत् तर्हि परतः आम्रेडिते परतः प्राक्तनस्य तत्र टेः प्लुतः स्वरितः भवति इति भावः। यतः अस्माभिः तु प्लुत उदात्तः इति पठितं खलु, वाक्यस्य टेः प्लुत उदात्तः इति आदौ पठितं, तदनन्तरं सः प्लुतः अनुदात्तः पठितः, इदानीं सः प्लुतः स्वरितः पठ्यमानः वर्तते। सम्यक्। इत्ययम् अत्र कश्चन विशेषः। अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति, कथयति क्षियाशीः। मूले सूत्रं पश्यामश्चेत् क्षियाशीः प्रैषेषु तिङाकाङ्क्षम् इति भवति सूत्रम्। साक्षात् अव्यवहितम् अग्रिममेव सूत्रं भवति। तत्र क्षियाशीः प्रैषेषु इति सप्तमी विभक्तेः बहुवचनान्तं भवति। तिङ् इति प्रथमान्तं भवति, आकाङ्क्षम् इति चापि प्रथमान्तं भवति। तत्र
स्वरितमाम्रेडिते सूयासम्मतिगोपकुत्सनेषु इत्यतः स्वरितम् इत्यनुवर्तते। वाक्यस्य टेः प्लुतोदात्तः इत्यतः टेः प्लुतः इत्यनुवर्तते। पदस्य इति च अधिकारः वर्तते। कः अर्थः इति चेत् मूले द्रष्टव्यम्। आकाङ्क्षस्य तिङन्तस्य टेः स्वरितः स्यात् आचारभेदे। क्रिया आशीः प्रैषश्च क्रियाशीः प्रैषाः तेषु क्रियाशीः प्रैषेषु। सम्यक्। आचारभेदे प्रार्थनायां नैव सत्यम्। आचारभेदः कस्य अर्थः कृतः अस्ति? क्रिया इत्यस्य अयमर्थः। तत्रैव मूले अग्रे पश्यन्तु एकां पङ्क्तिं त्यक्त्वा प्रार्थनायां, प्रार्थना इति कस्य अर्थः? तत्र आशीरर्थः कृतः वर्तते। आशिषः अर्थः प्रार्थना इति स्वीकृतः वर्तते। ततः आम् प्रैषार्थः, प्रैष इत्यस्य व्यापारणम् इति कथयन् अस्ति व्याख्याता। प्रैषः अर्थात् व्यापारणं येषु अर्थेषु गम्यमानेषु आकाङ्क्षस्य तिङस्य टेः स्वरितः प्लुतः भवति इति अर्थः। वस्तुतः प्रकृते टेः स्वरितः प्लुतः एतदनन्तरं पूर्णविरामः अथवा अर्धविरामः स्थापनीयः। ततः आचारभेदे नाम इदम् अग्रे उदाहरणम् अस्ति इति स्पष्टता तदा भवति इति। अतः क्रमशः इमे अर्थाः अत्र अवगन्तव्याः। अस्तु। व्याख्याता कथयति क्रिया आचारोल्लङ्घनम् इष्टाशंसनम् आशीः। सम्यक्। व्यापारणम् इति तु प्रैष इत्यस्य अर्थः मूले उक्तः वर्तते। उदाहरणं पश्यामः। अपि च साकाङ्क्षं नाम आकाङ्क्षया युक्तं यत् तिङन्तं पदं वर्तते तस्य टिसंज्ञकस्य भागस्य स्वरितप्लुतः भवति इति भावः। स्वयं हरथेन याति। स्वयं हरथेन इति एतावदुक्तं चेत् तिङन्तस्य कस्यचित् तत्र आकाङ्क्षा भवति। अथवा तिङन्तम् इदं पदं साकाङ्क्षं भवति इति भावः। अतः प्रकृते अस्य प्लुतविधानं प्रकृतसूत्रेण प्लुतस्वरितविधानं प्रकृतसूत्रेण भवति इति भावः। ततः अग्रे किं कथयति? उपाध्यायं पदातिं गमयति। अत्र तु किमिदं प्रत्युदाहरणं वा अथवा कथं? नैव, प्राक्तनस्यैव वाक्यस्य अयं भागः। स्वयं रथेन याति उपाध्यायं पदातिं गमयति। आचारस्य उल्लङ्घनं खलु। नाम कश्चन छात्रः धूर्तः रथं दृष्टवान्। रथे तु एकस्यैव जनस्य उपवेष्टुं स्थानं वर्तते। स्वयं तु रथेन गतवान्। उपाध्यायं तु पदातिं प्रेषयति, नाम सः पद्भ्याम् आगच्छेत् इति आचारस्य उल्लङ्घनप्रसङ्गः वर्तते अत्र। अतः एकमेव वाक्यमेतत् समग्रमपि उदाहरणं नाम उदाहरणवाक्यमेकमेव। प्लुतविधानं तु याति इत्यत्र विद्यमानस्य इकारस्य। ततः प्रार्थनायां प्लुतस्वरितविधानं क्षन्तव्यं। प्रार्थनायाम् अग्रे कथयति पुत्रांश्च लप्सीष्ट धनञ्च तात इत्यस्ति। नाम तात पुत्रान् लप्सीष्ट अपि धनमपि लप्सीष्ट इति भावः। लप्सीष्ट इति क्रियापदं वर्तते तिङन्तं, नाम साकाङ्क्षं तिङन्तं वर्तते। तस्य अन्त्यस्य प्लुतस्वरितविधानं प्रकृते भवति। क्षियाशीः प्रैषेर्तिङाकाङ्क्षम् इत्यनेन स्वरितः प्लुतः भवति इति भावः।
सम्यक्। व्यापारणे इत्यस्ति अग्रिमं। प्रैषः अर्थात् व्यापारणं। कटं कुरु ग्रामं गच्छ। नाम कटस्य निर्माणं कुरु ग्रामं गच्छ। अत्र व्यापारणार्थः अथवा प्रैषार्थः प्रकृते वर्तते। अत्रापि कुरु इत्यस्य क्षियाशीः प्रैषेषु तिङाकाङ्क्षम् इत्यनेन स्वरितप्लुतविधानं क्रियते इति उदाहरणनियमानि। दलकृत्यं पृच्छति किम् आकाङ्क्षं किम् इत्यस्ति खलु। दीर्घायुरसि अग्निदग्नीन् विहर। प्रकृते तत्र दीर्घायुः असि अग्नीन् विहर। प्रकृते असि इति यत् क्रियापदं वर्तते तस्य स्वरित प्लुतविधानं न भवति। कुतः? यतः निराकाङ्क्षत्वं तस्य वर्तते। यतः असि इति पदस्य विहर इति या क्रिया वर्तते तया क्रियया सम्बन्धः नास्ति। अतः साकाङ्क्षत्वमपि प्रकृते न गम्यते इति प्रकृते आकाङ्क्षं तिङन्तं पदं नास्ति इति कृत्वा स्वरितप्लुतविधानमपि न भवति इति भावः। व्याख्याता अत्र किं कथयन् अस्ति तत् पश्यामः। क्षियायां तु न प्रत्युदाहृतं नित्यसाकाङ्क्षत्वात्। नाम तत्र तु नित्यसाकाङ्क्षा भवत्येव इति भावः। न हि स्वयं हरथेन याति इत्युक्ते आचारभेदः गम्यते। किं तर्हि उपाध्यायं पदातिं गमयति इत्युक्ते। नाम तत्र प्रत्युदाहरणं न सम्भवति इति अस्य भावः। सम्यक्। अग्रिमं सूत्रं व्याख्याता त्यक्तवान् अस्ति, परन्तु वयं पठिष्यामः। मूले सूत्रं दृश्यते। अनन्त्यस्यापि प्रश्नाख्यानयोः इत्यस्ति। अनन्त्यस्य इति षष्ठीविभक्तेः एकवचनान्तं भवति। अपि इति अव्ययपदं भवति। प्रश्नाख्यानयोः इति तत्र सप्तमी विभक्तेः द्विवचनान्तं भवति। वाक्यस्य टेः प्लुतुदात्तः इत्यतः टेः प्लुतः इत्यनुवर्तते। स्वरितमाम्रेड्ये सूयासम्मतिकोपकुत्सनेषु इत्यतः स्वरितम् इति च अनुवर्तते। तत्र कः सूत्रस्य अर्थः इति चेत् मूले पश्यन्तु। अनन्त्यस्य अन्त्यस्यापि पदस्य अपि न तद् अन्त्यम् अपि लभ्यते। पदस्य टेः स्वरितः प्लुतः एतयोः नाम प्रश्नाख्यानयोः गम्यमानयोः इति भावः। प्रश्ने उदाहरति। अगमः पूर्वा तत्र अगमः इति वस्तुतः प्लुतचिह्नं विसर्गात् पूर्वं स्यात्। अगमः पूर्वान् ग्रामान् सर्वपदानाम् अयं। नाम सर्वेषु पदेषु तत्र प्लुतविधानं नाम अन्त्यस्य वा अनन्त्यस्य वा सर्वस्यापि अत्र स्वरितः प्लुतः भवति इति भावः। एवं खलु। ततः केन सूत्रेण? अनन्त्यस्यापि प्रश्नाख्यानयोः इत्यनेन। इति तु प्रश्नार्थे प्लुतविधानं दृष्टम्। आख्यानार्थे अग्रे उच्यते अगमान् पूर्वान् ग्रामान् इति। प्रकृते आख्यानमर्थात् उत्तरं नाम पूर्वं प्रश्नः आसीत्, प्रश्नस्य उत्तरमिदं प्रदत्तं वर्तते। अतः प्रकृते प्लुतविधानम् अनन्त्यस्यापि अन्त्यस्यापि भवति इति भावः। सम्यक्।
इति अस्मिन् सूत्रे भवति विशेषः। अग्रिमं सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति प्लुता वै, मूले पश्यामश्चेत् प्लुता वै च इदुतौ इति दृश्यते सूत्रं। तत्र प्लुतौ इति प्रथमाविभक्तेः एकवचनान्तं भवति, ऐचः इति षष्ठ्यन्तं भवति, ईदुतौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति, इति च उत च ईदुतौ इतरेतरयोगद्वन्द्वः भवति। तत्र वाक्यस्य टेः प्लुतोदात्तः इत्यतः प्लुतः इत्यस्य नैव गुरोरनृतोऽनन्त्यस्याप्यैकैकस्य प्राचाम्, परन्तु व्याख्याता किं कथयति, उदाहरणे गुरोरनृतः इति प्लुतः। एतेन सूत्रेण प्लुतविधानं भवति। प्रकृतसूत्रे प्लुत् इति पदस्य अपेक्षा अस्ति, तत् वाक्यस्य टेः प्लुतोदात्तः इत्यतः प्लुतः स्वीकर्तव्यः इति भाति। अस्तु पश्यामः। उदाहरणे गुरोरनृतः इति प्लुतः इत्युक्तं खलु, पश्यामः। सूत्रार्थः कः भवति, मूले अवलोकनीयः। दूराद्धूतादिषु प्लुतः विहितः, तत्रैव ऐचः प्लुतप्रसङ्गे तादावयाव इदुतौ प्लवेते। नाम दूराद्धूत इत्यादिभिः यत्र प्लुतः विहितः वर्तते तत्र यः एच वर्णः वर्तते तस्मिन् तद् एच वर्णस्य अवयवभूतः यः ह्रस्वः इकारः ह्रस्वः उकारः च यः भवति तस्य प्लुतविधानं प्रकृते क्रियते इति भावः। समीचीनं। तर्हि पश्यामः उदाहरणं किम्। ऐतिकायन औपगवा चतुर्मात्रौ अत्र एचौ सम्पद्येते इति। सम्यक्। प्रकृते गुरोरनृतो नन्त्यस्यापि कीकस्य प्राचाम् इत्यनेन ऐ इत्येतस्य प्लुतविधानं कृतमासीत् खलु, परन्तु अधुना ऐ इत्यत्र विद्यमानः यः इकारः वर्तते, वस्तुतः ए इति भवति खलु, इतिकायन इतिक इति सूत्रात् फ इति प्रत्ययादिकं कृत्वा ऐतिकायन इति भवति। अतः नैव वृद्ध्यानन्तरम् ऐ इति जायते खलु। अत्र मूलशब्द इतिकायन इतिक इति न एतिक इति अपि भवेत् खलु। अतः तत्र ए इत्यत्र विद्यमानः यः तस्य यः प्लुतः विहितः गुरोरनृतोऽनन्त्यस्यापि कीकस्य प्राचाम् इत्यनेन तत्र ए इत्येतस्य यः इकारः वर्तते अवयवः तस्य प्लुतः, अवशिष्टः कः, तस्मादपि पूर्वम् अकारः, तस्य च एका मात्रा आहत्य मात्रा चतुष्टयं भवति। तदेव उक्तं चतुर्मात्रौ ऐचौ सम्पद्येते। एवमेव औपगवः इत्यत्रापि भवति खलु। तर्हि औपगव औ इत्यत्र यः वर्तते उकारः तस्य एका मात्रा भवति, अकारस्य च एका मात्रा भवति। अतः आहत्य प्रकृते मात्रा चतुष्टयं भवति इति भावः। अत्र वस्तुतः औपगव इत्यत्र मूलतः तु शब्दः उपगु इत्येव भवति खलु। औपगव इति स्वीकृतः चेत् वस्तुतः औपगवः इति पश्यामश्चेत् तर्हि तु इतः पूर्वम् उपगु इति आसीत्। उ इत्येतस्य स्थाने वृद्धिः भवति खलु, नाम तद्धितप्रत्ययः अत्र कश्चन वर्तते। एवं खलु। अतः प्रकृते औ इति स्वीकर्तव्यः चेत् तर्हि तु अ इति पूर्ववर्णः स्वीकर्तुं न शक्यते, आ इति स्वीकर्तव्यः। आ उ अनयोः नैव, तथापि नास्ति खलु। आ इ इति मेलनेन ए इति जायते, अ इ इति मेलनेन ए इति जायते, अ उ इति मेलनेन ओ इति जायते। सम्यक्। एकवारं काशिकाकारमपि अत्र पश्यामः किं कथयति। दूराद्धूतादिषु प्लुतो विहितः, तत्र ऐचः प्लुतप्रसङ्गे तदवयव भूतौ इदुतौ प्लुतौ ऐतिकायनः औपमन्यव। अत्र यद् इवर्णो वर्णयोः अवर्णस्य च संविभागः
यदा यदा इवर्णाववर्णयोः अवर्णस्य संविभागः तदा इदुतौ द्विमात्रौ एतेन प्लुतौ क्रियेते। प्लुतौ हि क्रियानिमित्तोऽयं व्यपदेशः इदुतौ प्लवेते वृद्धिं गच्छतः इत्यर्थः। तावतीश्च सा प्लुतिर्भवति यया तौ एचौ त्रिमात्रौ सम्पद्येते। यदा तु अर्धमात्रा अवर्णस्य अध्यर्धमात्रा इवर्णोवर्णयोः तदा अर्धतृतीयमात्रौ क्रियेते। भाष्ये तु उक्तम् इष्यते च चतुर्मात्रः प्लुतः। तत् कथं? समप्रविभागे इदुतोः अनेन त्रिमात्रः प्लुतः विधीयते। इदुतोः त्रिमात्रः प्लुतः नाम भाष्ये अत्र चतुर्मात्रत्वम् इष्टं वर्तते। अतः तद् व्याख्याता कथयन् पश्यामः। नाम चतस्रः मात्राः कथं पूर्तिं गच्छन्ति इति विषयः द्रष्टव्यः वर्तते। कथयति एचौ समाहारवर्णौ तत्र मात्रा अवर्णस्य मात्रा इवर्णोवर्णयोः सम्यक् तत्र ईदुतोः प्लुते कृते तयोः तिस्रो मात्रा अवर्णस्य चैका मात्रा इति समुदायश्चतुर्मात्रा इत्यर्थः। सम्यक्। परन्तु अस्तु समग्रं पठामः किं कथयति एषः। ननु अत्र अर्धमात्रा अवर्णस्य अर्धमात्रा इवर्णयोः इति मते मध्ये पूर्णविरामः वारणीयः इति मते चतुर्थमात्रौ अप्येतौ प्राप्नुतः सत्यं चतुर्मात्रः प्लुत इष्यते इति भाष्यात् समविभागः एव आश्रीयते इति भावः। परिगणनमाह प्रश्नान्तेत्यादि मूले परिगणनं क्व कृतमस्ति? कस्य परिगणनस्य विषये इदमुच्यमानं वर्तते? तत्तु अप्रगृह्यस्य इत्यत्र गतवान् अग्रे। एवाश्रीयते इति भावयदनन्तरं पूर्णविरामः स्थापनीयः वर्तते। परिगणनमाह इति अग्रिमः विषयः भाति। अस्तु तर्हि चतुर्मात्रः प्लुत इष्यते इति भाष्योक्तरीत्या प्रकृते प्लुतविधानम् अवगन्तव्यम् इति मम भाति। तर्हि तदेव भाष्येष्ट्या अत्र मात्राचतुष्टयं नाम चतुर्मात्रः अयं प्लुतः अपेक्षितः इति वक्तव्यम्। अन्यथा ऐतिकायनः इत्यत्र तु मूलशब्दः इतिक इति भवति। औपगव इत्यत्र उपगु इति भवति। ततः वृद्ध्या अत्र ऐ अपि च औ इति लभ्यते। ऐ इत्यस्य औ इत्यस्य च यदि प्लुतः विहितः एवं खलु तर्हि प्रकृते अस्तु इ इति अंशः तु भवत्येव। सः तु मूलशब्दे इतिक इत्यत्र इ अस्ति उपगु इत्यत्र उ इति अस्ति। तर्हि तस्य प्लुतत्वेन मात्राचतुष्टयं वृद्ध्या अत्र तर्हि कः वर्णः कल्पनीयः? वृद्ध्या नाम ऐ इत्येव आगच्छति खलु वर्णः। तस्य तु पूर्ववर्णः आ इति न भवितुमर्हति खलु। आ इत्यपि वस्तुतः आ अथवा अ इत्येव भवेत्। यतः तत्र आ इति तु ए इति तु अ इ अनयोः संयोगेन लभ्यते। आ इ अनयोः संयोगेनापि लभ्यते तु गुणः भवति। ओ इत्यपि अ उ आ उ अनयोः संयोगेन लभ्यते। परन्तु वृद्ध्या चेत् भाव्यं तर्हि तु वयं किं कुर्मः? आ ऐ अथवा अ ऐ वृद्धिः भवति। ऐ इति जायते एवं खलु। तर्हि प्रकृते पूर्ववर्णत्वेन नाम इकारात् पूर्वस्वरः उकाराच्च पूर्वस्वरः प्रकृते यः कोऽपि ग्राह्यः तस्य एका एव मात्रा ग्राह्या। अतः एव आहत्य चतुर्मात्रः अत्र अयं नाम प्लुतः सम्पद्यते इति भावः। एतेन सूत्रेण अस्माभिः प्लुतविधानमेव खलु क्रियमाणं वर्तते। प्लुतः ह्रस्व उकारः यः वर्तते ह्रस्व इकारः च यः वर्तते तस्य प्लुतविधानमत्र क्रियमाणं वर्तते इत्यस्ति। इति एतावान् विशेषः एतत् सूत्रगतः भवति। तत्र व्याख्याता तु अग्रिमसूत्रे यद् वार्तिकं पठितं वर्तते तद् वार्तिकविषये चर्चां कुर्वन्नस्ति। वयं तावत् इदानीम् अग्रिमं सूत्रम् आदौ पठामः। पश्चात् वार्तिकप्रसङ्गः यत्र उपस्थितः भवति तत्र वार्तिकविषये चर्चां करिष्यामः। एवं खलु। अस्तु सूत्रं भवति
एचो प्रगृह्य स्यादूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ इति। तत्र पदच्छेदं पश्यामश्चेत् एचः षष्ठीविभक्तेः एकवचनान्तं भवति। अप्रगृह्यस्य षष्ठीविभक्तेः एकवचनान्तं भवति। अदूरात् इति पञ्चमी विभक्तेः एकवचनान्तं भवति। हूते इति सप्तमी विभक्तेः एकवचनान्तं भवति। पूर्वस्य षष्ठीविभक्तेः एकवचनान्तं भवति। अर्धस्य षष्ठीविभक्तेः एकवचनान्तं भवति। आत् प्रथमैकवचनान्तम्। उत्तरस्य षष्ठी एकवचनान्तम्। इदुतौ प्रथमाविभक्तेः द्विवचनान्तम्। न प्रगृह्यम् अप्रगृह्यं तस्य अप्रगृह्यस्य। न दूरम् अदूरं तस्मात् अदूरात्। इति च उत च इदुतौ इतरेतरयोगद्वन्द्वः अत्र भवति। इति च उत च इत्यत्र। एवञ्च एचः अप्रगृह्यस्य अदूरात् हूते पूर्वस्य अर्धस्य आत् उत्तरस्य इदुतौ आहत्य नवपदानि अस्मिन् सूत्रे वर्तन्ते। तत्र प्रकृतसूत्रे प्लुतः इत्यनुवर्तते। वाक्यस्य रेः प्लुतुदात्तः इत्यत एव वा? अस्तु, कः सूत्रार्थः मूले द्रष्टव्यः। अप्रगृह्यस्य प्रगृह्यसंज्ञा कस्य भवति इति वयं जानीमः। ईदुद्वयद्विवचनं प्रगृह्यम् अधसोमात्शे निपात एकदनाङ् इत्यादिकं प्रगृह्यप्रकरणम् अस्माभिः पठितं वर्तते। मूले कथयति तद्भिन्नम् अत्र अपेक्षितं। मूले कथयति अप्रगृह्यस्य एचः नाम तादृशः एज्वर्णः यः प्रगृह्यसंज्ञां न भजते। दूराद्धूते प्लुतविषये नाम दूराद्धूते च इत्यादिना यत्र प्लुतविषयः भवति पूर्वस्य अर्धस्य आकारः प्लुतः। एवं खलु पूर्वार्धभागस्य तत्र प्लुतविधानम् आकारत्वेन भवति इति भावः। अर्धस्य आकारः प्लुतः स्यात्। उत्तरस्य तु अर्धस्य इदुतौ स्तः। उत्तरतः अर्धभागः यः अवशिष्टः तस्य तु इदुतौ भवतः। सम्यक् इति सूत्रार्थः। तत्र उदाहरणे प्रवेशात् पूर्वं प्रकृते केचन अर्थाः वर्तन्ते। तेषु अर्थेषु एव एषा व्यवस्था भवति तदुच्यमानं वर्तते। व्याख्याता कथयति परिगणनमाह प्रश्नान्ते इत्यादिना वार्तिकम् अत्र वर्तते। कथं प्रत्यभिवादयाज्यान्तेष्वेव। पुनः पठामि। प्रश्नान्ताभिपूजितविचार्यमाणप्रत्यभिवादयाज्यान्त क्षन्तव्य प्रत्यभिवादपूजितविचार्यमाण क्षन्तव्य प्रश्नान्ताभिपूजितविचार्यमाणप्रत्य पुनः वदामि क्षन्तव्य प्रश्नान्ताभिपूजितविचार्यमाणप्रत्यभिवादयाज्यान्तेष्वेव। समीचीनम्। अत्र प्रश्नान्तञ्च अभिपूजितञ्च विचार्यमाणञ्च प्रत्यभिवादश्च याज्यान्तञ्च अथवा सर्वत्र पुंलिङ्गतया अपि निर्देशः कर्तुं शक्यते। प्रश्नान्ताभिपूजितविचार्यमाणप्रत्यभिवादयाज्यान्ताः तेषु इतरेतरयोगद्वन्द्वः एव एव इति अव्ययपदं भवति। सम्यक्। तत्र पूर्वं सूत्राणि व्याख्यातानि खलु। अनुदात्तं प्रश्नान्ताभिपूजितयोः। तर्हि प्रश्नार्थः अभिपूजितार्थः अत्र परिगणितः अस्ति वाक्ये। एवमेव विचार्यमाणार्थः अपि परिगणितः वर्तते। प्रत्यभिवादेषु प्रत्यभिवादार्थोऽपि अत्र परिगणितः वर्तते। याज्यान्तः अतः याज्यार्थोऽपि अत्र परिगणितः वर्तते। सम्यक्। अतः तेषाम् अर्थानां पठनम् अस्माभिः कृतं वर्तते एव। एषु अर्थेषु गम्यमाने एव प्रकृतसूत्रेण यः प्लुतः उच्यमानः भवति अस्ति सः प्लुतः भवति इति भावः। उदाहरणानि
वयम् अग्रे पठिष्यामः, अग्रिमपाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च तत्र वैदिकप्रकरणस्यास्य अष्टमस्य अध्यायस्य अस्माकं क्रमे तृतीय एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।